मुनिराजान चिंतयन्तु। करोड़ों मुनिराज चारों तरफ हैं, मैं बीच में। सर्वेपि स्वकीय ध्याने संलग्नाः। अत्यन्तमेव औष्ण्यं कुत्रचिद् वर्षा शैत्यं सर्पः सरति। नैके जीवाः तत्र दुःखमुत्पादयितुं तत्र उपस्थिताः। नैकानि कारणानि तथापि अष्टवर्षीयाः नववर्षीयाः बालसदृशाः मुनिराजाः परमपूज्याः अल्पे वयसि अपि घोरं तपः तपन्ति। तादृशान् सर्वान् मुनीन् प्रणम्य तेषां चरणयुगले वन्दनां कृत्वा वयं मङ्गलाचरणं विदद्महे। सावधान। ॐ नमः सिद्धेभ्यः। ॐ नमः सिद्धेभ्यः। ॐ नमः सिद्धेभ्यः। ॐ शुद्धात्मने नमः। नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वज्झायाणं नमो लोये सव्वसाहुणम्। सर्वव्याप्यैकचिद्रूप स्वरूपाय परात्मने स्वोपलब्धिप्रसिद्धाय ज्ञानानन्दात्मने नमः। एष सुरासुरमणुसिन्द वन्दितं धोदगाहिकम् अमलं प्रणमामि वड्ढमाणं तीर्थं धम्मस्सकतारम्। बोलो आचार्य श्री कुंद कुंद देव की, श्री अमृतचंद्र आचार्य देव की जय हो। आचार्य कुंद कुंद देवैः विरचितोऽयं ग्रन्थः प्रवचनसाराभिधेयः अस्माकं समक्ष अत्र विराजितः। ग्रन्थेऽस्मिन् त्रयः महाधिकाराः वर्तन्ते: ज्ञानतत्त्वप्रज्ञापनं, ज्ञेयतत्त्वप्रज्ञापनं, चरणानुयोगसूचकचूलिका च। प्रायः नैकाः गाथाः अस्य ग्रन्थस्य महत्त्वपूर्णाः गाथाः वर्तन्ते, यतो हि तासाम् अध्ययनम् अस्माकं जीवनस्य महत्परिवर्तकं भवितुम् अर्हति। अतः अस्य ग्रन्थस्य नैकाः गाथाः महत्त्वपूर्णाः वर्तन्ते। प्रायः प्रवचनसभासु तासां महत्त्वपूर्णानां गाथानां चर्चा तु भवति, परन्तु तासां बीजभूतानां गाथानां चर्चा न भवति। किमुक्तं? महत्त्वपूर्णगाथाः यथा समयसारे का गाथा महत्त्वपूर्णा है ना, 73 इति उच्यते, 38 इति उच्यते, परन्तु 36-37 न उच्यते। अतः 38 क्रमाङ्के विद्यमानायाः गाथायाः माहात्म्यम् अस्ति एव, परन्तु तत्र बीजभूता गाथा का वर्तते इति चेत् 36तमा गाथा, 37तमा गाथा च। तथैव यदा प्रवचनसारस्य अपि महत्त्वपूर्णानां गाथानां विषये चिन्तनं भवति, तत्र नैकाः गाथाः सन्ति। तत्र ज्ञानतत्त्वप्रज्ञापन अधिकारे 4 अन्तराधिकाराः भवन्ति। मम भाषाः सर्वे अवगच्छन्ति न? शुद्धोपयोग अधिकारः, ज्ञान अधिकारः,
सुखाधिकारः शुभपरिणाम अधिकारः। शुभपरिणाम अधिकारे कस्य चर्चा, कस्य महत्वम्? शुभपरिणाम अधिकारे शुभपरिणामस्य चर्चा नास्ति। अधिकारस्य नाम वर्तते शुभपरिणाम अधिकारः, परन्तु शुभपरिणाम अधिकारे शुभपरिणामस्य चर्चा नास्ति, शुभपरिणामस्य महत्वं नास्ति। यदि शुभपरिणामस्य महत्वं नास्ति तर्हि किम् अस्ति? शुभपरिणामस्य व्यर्थतायाः निरूपणं। किमस्ति? शुभपरिणामानां व्यर्थतायाः निरूपणम्। अहं मम जीवने पञ्चपरमागमान् स्मृतवान्, अहं विद्वान्, अहं स्वाध्यायी, अहं अर्चकः, अहं तपस्वी इत्यादि शुभपरिणाम आविष्टजीवस्य शुभपरिणामैः व्यर्थता एव साधिता इति प्रतिपादयितुम् अयं अधिकारः वर्तते। किमिति चेत् अवश्यमेव अस्य प्रवचनस्य अन्तिमे भागे भवन्तः सर्वे अपि अवश्यमेव ज्ञास्यन्ति अत्र किं तत्त्वमस्ति। अस्तु, शुभपरिणाम अधिकारः। तत्र महत्वपूर्णा गाथा वर्तते 6-7, परन्तु तस्याः चर्चा इदानीं न क्रियते। का गाथा अस्ति? 6-7 अर्थात् 70 अर्थात् 70, 6-7 इति 76। तस्याः गाथायाः चर्चा इदानीं न क्रियते। तस्याः बीजरूपायाः 1-7तमा गाथा। का गाथा अस्ति? 1-7तमा। अस्तु, अपि च इयं गाथा अस्य अधिकारस्य तृतीया गाथा अस्ति। 69 गाथातः अस्य अधिकारस्य आरम्भः वर्तते। अतः इदानीं शुभपरिणाम अधिकारस्य एव आरम्भात् वयं ग्रन्थं पश्यामः। पृष्ठक्रमाङ्कः मम ग्रन्थे वर्तते 14-100। शुभपरिणाम अधिकारः, गाथा क्रमाङ्क 69, 69 इति है न। पृष्ठक्रमाङ्कः 14-100। सर्वे इदानीं द्रष्टुं शक्नुवन्ति। एकं ग्रन्थं यच्छतु तत्र। प्रवचनसार इति ग्रन्थः नापेक्षते। अस्तु, चलो इदानीं मया सह वदन्ति अथवा अहं वदामि भवन्तः। शुभपरिणाम अधिकारः अथ शुभपरिणाम अधिकार प्रारम्भः। अथ इंद्रिय सुख स्वरूप विचारम् उपक्रममाणः तत्साधनस्वरूपम् उपन्यस्यति। अथ शुभोपयोगसाध्यत्वेन इंद्रिय सुखम आख्याति। एकवारं पुनः पठामः। अथ शुभपरिणाम अधिकार एकत्र। अथ शुभपरिणाम अधिकार प्रारंभः। अथ इंद्रिय सुखस्वरूप विचारम् उपक्रममाणः तत्साधनस्वरूपम् उपन्यस्यति। अथ शुभोपयोग साध्यत्वेन इंद्रिय सुखमाख्याति। इदानीं यदि व्यापारे सफलता इष्यते चेत् किं कर्तव्यं? हिन्द्याम् उत्तरं दातुं शक्यते। मनसि चिन्तयन्तु। यदि व्यापारे सफलता इष्यते चेत् किं कर्तव्यं? यदि करियर मध्ये प्रथमस्थानम् इष्यते चेत् किं कर्तव्यं? यदि अधिकाधिक कारयानानां तत्र समवायः सम्बन्धः कर्तव्यश्चेत् किं कर्तव्यम् अस्माभिः? कुत्र स्टाक् मार्केट् मध्ये अस्माभिः धनं दातव्यं, कुत्र योजनीयं? तत्र कारणभूतं किं?
इदानीं मुकेश अंबानी सदृशः यदि अहं भवितुम् ईहे तो मया किं कर्तव्यम्? मेहनत, श्रमः। गलत जवाब। अत्र आचार्यः वदति शुभ परिणामः। यदि भवान् मुकेश अंबानी भवितुम् इच्छति तो शुभ परिणामं करोतु। आकिंचन यदि धनं प्राप्तुम् इच्छति तर्हि किं कर्तव्यं? शुभ परिणामः। यः शुभ परिणामं करोति सः धनी भवति। यः बिजनेस मध्ये इन्वेस्ट करोति सः निर्धनः भविष्यति। लोकस्य उत्कृष्टतया यदि इन्द्रिय सुखस्य अवाप्ति यदि इष्यते, इदानीं पश्यन्तु, अत्र पश्यन्तु किं लिखितमस्ति? अथ इंद्रिय सुख स्वरूप विचारम उपक्रममाणः। इंद्रिय सुख, इंद्रिय सुख अर्थात अंबानी लाइफ है ना। स्वर्ण प्रासादाः, सहस्रशः यानानि, कोटिशः सेवकाः, सहस्रकोटिशः रूप्यकाणि, स्वकीयं प्राइवेट हेलीपैड जेट यत्किंचिदपि इष्यते तत्सर्वम्, ऐलैंड मध्ये अपि स्वकीयं है ना, यत्किंचिदपि हाँ तत्सर्वमपि इदानीं यत्किंचिदपि चिन्त्यते तत्सर्वम् इन्द्रियसुखस्यैव भेदः। इदानीं यदुक्तं भवद्भिः है ना, तत्सर्वमपि इन्द्रियसुखं न वा है ना। इदानीं किम् उच्यते? इन्द्रियसुखस्य विचार उपक्रममाणः। इदानीम् इन्द्रियसुखम् अहं कथम् अवाप्तुं शक्नोमि तस्य विचारः। अग्रे तत् साधन लिखितमस्ति। तत् साधन, तस्य साधनं, कस्य साधनं? इन्द्रियसुखस्य अर्थात अंबानी लाइफ साधनम है ना। धनवत्वं कुतः आयास्यति है ना, धनवान मैं कैसे हूँ इत्यस्य मार्गः तत् साधनभूत। साधनं जानन्ति? साधनं किं भवति? साधनद्वारा साध्यसिद्धिः भवति। यदि साधनम् अस्ति तो साध्यसिद्धिः भवति, यदि साधनं नास्ति तो साध्यसिद्धिः न भवति। इदानीं साध्यसिद्धिः का? इन्द्रियसुखं है ना। उत्कृष्ट स्पर्श विषयाः, उत्कृष्ट रसना विषयाः, उत्कृष्ट पंचेन्द्रिय विषयाः है ना। बिजनेस क्लास एरोप्लेन यत्किंचिदपि, वायुयानं यत्किंचित् सर्वमपि इदानीं तत् किम्? इंद्रिय सुखम। अग्रीड है ना। अतीन्द्रिय सुखम तो नास्ति तस्य समीपे। इदानीम् अस्माकमपि जीवने लक्ष्यमस्ति ना, मेरा बेटा किं भविष्यति? इंद्रिय सुखधारी भविष्यति। शास्त्रीं कृत्वा इंद्रिय सुखस्य पुजारी भविष्यति। विद्वान् भूत्वा अविद्वान् पूर्ण कार्यं करिष्यति इति अस्माकं सर्वेषामपि स्वप्नं। तर्हि किं स्वप्नम्? इंद्रिय सुखम। तस्य स्वप्नस्य साधनं किम् अस्ति? तत् साधन स्वरूपम् उपन्यस्यति। तस्य साधन स्वरूपं किम्? तस्सात् अग्रे किं लिखितमस्ति? शुभोपयोग साध्यत्वेन इंद्रिय सुखम आख्याति। यदि इंद्रिय सुखम साध्यम तत्र साधनं किम्? शुभोपयोग साध्यम इंद्रिय सुखम। शुभोपयोग द्वारा साध्यम इति। शुभोपयोग साध्यम लिखितम्। शुभोपयोग द्वारा साध्यम, शुभोपयोग निरूपित साध्यताश्रयः। तो शुभोपयोग द्वारा साध्यम इसका अर्थ किम्? यदि शुभोपयोग साधनम् अस्ति तो साध्यं भवति, साधनं नास्ति तो साध्यं न भवति। अत्र साधनं किम्? शुभोपयोगः। साध्यं किम्? पैसा प्राप्तिः है ना, धन प्राप्तिः साध्यं। हाँ, इदानीं यदि साधनं नास्ति अर्थात यदि शुभ परिणामः बोलो ना नास्ति तर्हि इंद्रिय सुखम न प्राप्यते। और यदि शुभ परिणामः अस्ति तर्हि
इंद्रिय सुखम प्राप्यते। साधन साध्ये अविनाभावं सर्वे जानन्ति न। अत्र प्रथमे एव चिन्तयन्तु, अग्रे अधिकारस्य अध्ययनं क्रियते, ततः पूर्वमेव आचार्याः पृच्छन्ति अग्रीड अथवा नॉट अग्रीड, एतद् भवताम् अनुमतम् अस्ति अथवा एतद् भवताम् अनुमतं नास्ति। यदि अनुमतं चेत् अग्रे पठन्तु, नास्ति अनुमतं चेत् अग्रे गच्छन्तु। अग्रे गच्छन्तु जानन्ति न, अग्रे गच्छन्तु। यदि अद्य मुकेश अंबानी धनवान् अस्ति, किमर्थं धनवान्? यतोहि सः श्रमं कृतवान्, यतोहि सः शुभपरिणामं कृतवान्। अद्य बिल गेट्स बहु धनिकः अस्ति, किमर्थं? यतोहि माइक्रोसॉफ्ट निर्माणं कृतवान्। अरे माइक्रोसॉफ्ट सदृश इतोपि निर्मातारः वर्तन्ते अस्यां भुवि, परन्तु ते तथा धनं न अवापुः, न अवापुः अर्थात न प्राप्तवन्तः। केवलं सः बिल गेट्स एव प्राप्तवान्। किमर्थं? यतोहि बिल गेट्स अपि अनुमतम् अथवा न अनुमतं वदन्तु, मौनम् अर्थात अननुमतं। शुभ परिणाम, बिल गेट्स अपि किं कृतवान्? पूर्वं शुभ परिणामं कृतवान्। कदा कृतवान्? पूर्वस्मिन् जन्मनि। अच्छा, एतस्मिन् जन्मनि सः एतत् सर्वं प्रयत्नं श्रमं कृतवान्, तस्य फलं किम्? तस्य फलस्य विषये तु अहं किं वदामि? यदि वदामि चेत् मम एव दुर्भाग्यं। नाम केचन जनाः आगत्य मां तत्र धरन्ति के एतत् सर्वं वदति, बिल गेट्स अग्रे गत्वा एकेन्द्रिये गच्छति। न गमिष्यति। इदानीं कृतस्य श्रमस्य फलं तु अग्रे एकेन्द्रियादि पर्यायः, परन्तु इदानीं यद् धनं प्राप्यते तेन तस्य कारणं किमस्ति? पूर्वस्मिन् जन्मने कृतं शुभपरिणाम कृतः। एतद् अनुमतं चेद् अग्रे चलामः, नानुमतं चेद् अस्य अधिकारस्य अध्ययनस्य एव किमपि नाम व्यर्थमेव अध्ययनं। यदि स्वीकारः एव नास्ति चेत् तर्हि अध्ययनस्य अपि फलं नास्ति। अस्तु, तर्हि तदेव शुभोपयोगसाध्यत्वेन इन्द्रियसुखम् आख्याति। अस्तु, तर्हि पठामः। साक्षात् इदानीं गाथापाठस्य अवसरः नास्ति, हिन्द्यामेव गाथापाठं कृत्वा अग्रे चलामः। देवगुरु यति अर्चनार दान उपवासादि अरे शुभ उपयोग से जो युक्त वह अवगतम। तर्हि अत्र भूमिका रूपेण एकमेव उक्तं, विषय सुख अवाप्तेः एकः एव मार्गः है ना। यदि धनाढ्यः यः कोऽपि जीवः अग्रे गत्वा करियर मध्ये सक्सेसफुल भवितुम् अर्हति चेत् किं कर्तव्यं तेन? शुभपरिणाम। परीक्षायाम् उत्तमान् अङ्कान् अवाप्तुम् इच्छति चेत् किं कर्तव्यं? स्वाध्यायं त्यक्त्वा यदि परीक्षायाः अभ्यासं करोति चेत् तस्य फलं किम्? एकेन्द्रियादि गतयः है ना। यत्र कुत्रापि जगति उपलब्धिः यदि दृश्यते तस्य कारणम् एकमेव, अन्यथा किम् अस्ति? व्यभिचारी साधनं भविष्यति। यदि व्यभिचारः दृश्यते चेत् साधनसाध्यसम्बन्धः एव न भवति। यथा इदानीं यदि शुभपरिणामः नास्ति, विषयसुखप्राप्तिः भवति चेत्, अवगतं, तर्हि किं भविष्यति? अरहन्तादीनां सर्वोत्कृष्टलक्ष्मी रावणादिभिः अपि प्राप्तुं शक्यते। तीर्थंकर प्रकृतेः सह प्रकृत्या सह समोशरणादि विभूतीनां तत्र प्राप्तिः भवति है ना। यदि शुभपरिणामः पूर्वं नास्ति, शुभपरिणामस्य अभावे यदि सुखसमृद्धिः प्राप्यते, तर्हि
कपिलादीनामपि समोशरणं सम्भवति। अवगतम्? तर्हि अतः साधनस्य व्यभिचारः अत्र नास्ति इति स्वीकर्तव्यं, है न? अन्यथा अनेके दोषाः तत्र आपतन्ति। पुनः 10 वारमेव आचार्याः पृच्छन्ति, अनुमतं चेत् अग्रे पठामः। एतदनुमतं? इदानीं शुभपरिणाम द्वारा भवान् सक्सेस्फुल् भविष्यति, धनाढ्यः भविष्यति, इतोपि नाम सहस्रशः, तदेव पर्सनल प्राइवेट जेट, हेलिपैड, एतादृशम्, एतत्तु किमस्ति, एतत्तु एकमेव प्रकोष्ठं भविष्यति, इतोपि एतादृशाः नाम सहस्रशः प्रकोष्ठाः भविष्यन्ति। एतत् चिन्तयन्तु, स्वकीयम् एतत् सर्वमपि भवान् लप्स्यते अग्रे गत्वा। प्राप्तम्? इदानीं किं प्राप्तं? शुभपरिणामद्वारा इन्द्रिय सुखं। किं प्राप्तम्? इदानीम् आचार्यः वदति नहीं, इन्द्रिय सुखं नामतः केवलं सुखं। यथा स्त्रियः तत्र आभूषणानि धरन्ति, एकं वर्तते नाम स्वर्णाभूषणम्, एकं वर्तते स्वर्णसदृशं केवलं दृश्यते परन्तु स्वर्णस्य नास्ति, लोके तद् इमिटेशन् ज्वेलरी इति उच्यते, है न? तर्हि एका काचित् इमिटेशन् ज्वेलरी धृत्वा अहं तु बहु एतद् अत्यन्तमेव मानिनी भूत्वा इतस्ततः भ्रमति। इदानीम् अन्यया कयाचित् सा दृष्टा कि अरे इमिटेशन् धृत्वा भ्रमति, इदानीं सा प्रदर्शयति, एतत् पश्यतु, एतत् किमस्ति? असली माल्। तव किमस्ति? तव किमस्ति? तत् स्वर्णवत् दृश्यते परन्तु तत् किमस्ति? स्वर्णस्य 1% अपि तत्र नैकट्यं नास्ति तस्य, है न? स्वर्णः कुत्र? तव इमिटेशन् ज्वेलरी कुत्र? अपि च अपरा इतोपि एका नाम इतोपि महती काचित्, सा किं कृतवती? लोह आभूषणेषु वाटर् कलर् द्वारा येल्लो कृत्वा धृतवती। तस्याः स्तरं तु इमिटेशन् तः अपि हीन। तथैव अशुभपरिणामानां गतिः। अवगतं? तर्हि इदानीम् इन्द्रियदुःखानां गतिः तु अधः एव वर्तते, परन्तु इन्द्रियसुखानामपि अपशब्देषु औकात् इमिटेशन् वदेव वर्तते, तस्य मूल्यम् अधिकं नास्ति। वास्तविकं यद् अतीन्द्रियं सुखमस्ति तत् समक्षे एतत् सर्वमपि दुःखमेव। अतः 1 गाथा इदानीम् आरब्धव्या आसीत्, परन्तु केवलं गाथापाठ सामान्यम् अर्थं च वीक्ष्य समापयामः, है न? 1 गाथायाः तत्र उत्थानिकां पश्यन्तु। अथ एवं दृश्यते, अथ एवं इन्द्रियसुखम् उत्क्षिप्य अर्थात् नहीं, इदानीम् अग्रे निक्षिप्य, नाम 4 बालकाः गच्छन्ति, ओए भवत्सु कार्यं कः करिष्यति? तर्हि 3 बालकाः किं कुर्वन्ति? एकम् उक्षिपन्ति अग्रे, है न? कि एषः करिष्यति इति इन्द्रियसुखम् उत्क्षिप्य नाम अग्रिमुखी कृत्य अनन्तरं तस्यैव दुःखे प्रति पहले खुद उसको आगे लाया, ओ इंद्रिय सुख आओ आओ आओ, चल दुखों में, दुखे प्रक्षिपति, है ना? तरी गाथा अस्ति, सुखम सहावसिद्धम नत्थि सुराणं पे सिद्धमुपदेशे ते देह वेदनट्ठा रमन्ति विषये सुरं मेषु। केवलम् एकमेव उदाहरणं दत्वा इतः विरमामः। एकः बालकः भवत्सु अत्यन्तमेव स्वस्थः अस्ति, कश्चित् अत्यन्तं स्वस्थः कोऽपि अस्तु भवतु, सः वदति अहम् अत्यन्तमेव स्वस्थः, भाई साहब अहम् अत्यन्तमेव स्वस्थः। एते सर्वे मूर्खाः। किमर्थम्? अहं प्रतिसप्ताहं तत्र रुग्णालयं गच्छामि, प्रतिसप्ताहं 10 वैद्याः मां निरीक्षन्ते, 10 वैद्याः। अपि च अहं तत्र विटामिन् ए बी सी कैल्शियम् इत्यादि कृत्वा आहत्य 50 गोलिकाः प्रतिदिनं खादामि।
मम शरीरं प्रति सप्ताहं सिटी स्कैन अपि भवति, एक्सरे अपि भवति, है ना, SGPT SGOT इत्यादि रिपोर्ट्स सर्वं प्रति सप्ताहं भवति। अहम् अत्यन्तमेव स्वस्थः। एषः अकिञ्चनः, न किञ्चन, न किञ्चित् करोति, गोलिकां न खादति, रिपोर्ट्स न करोति, एकं वैद्यमपि न पश्यति, एषः अस्वस्थः। कः स्वस्थः, कः अस्वस्थः? तथैव एकः वदति अहं सुखम् अवाप्तुं स्पर्शविषयेषु, रसनेन्द्रियविषयेषु, गन्धविषयेषु, वर्णविषयेषु, शब्दविषये, श्रोत्रेन्द्रियविषयेषु, पंचेन्द्रियविषयेषु अत्यन्तमेव निमग्नो भूत्वा वर्ते, एषः तु सुखेषु नैव गच्छति। नाम इन्द्रियविषयेषु एषः न गच्छति। एषः तु रात्रिभोजनमपि न करोति। रात्रिकाले 12 ओहो रात्रिभोजनम् आनन्दकारी भवति। जानन्ति न? सर्वे कुर्वन्ति, सर्वे न कुर्वन्ति, केचन कुर्वन्ति। आनन्दकारी भवति इति कृत्वा कुर्वन्ति चेत् इतोपि दोषाय, दोषवशात् कुर्वन्ति चेत् चिन्ता नास्ति। भवतु तर्हि एतत् सर्वमपि, तर्हि अत्रैव लिखितं, ते देहवेदनट्ठा रमन्ति विषयेषु रम्येषु। यस्य देहवेदना अधिका सः जीवः इतोपि अधिकतया विषयेषु रमते, यस्य देहवेदना न्यूना सः विषयेषु न रमते। अतः यः कोऽपि जीवः यदि वदति कि अहं विषयेषु रमे, तर्हि सः अवश्यमेव रुग्णालयस्य यथा जीवः आसीत् तादृशः एव अयमपि वर्तते। समझ में आया नहीं उदाहरण रुग्णालय का? तो उसके जितना ही वो स्वस्थ है डॉक्टरों के बीच में रहने वाला, ऐसे ही इंद्रियों के बीच में रहने वाला उतना ही सुखी है। उसका सहाव सिद्धम वास्तविकम यत् सुखम अस्ति स्वर्णवत् तादृशं सुखम तो उत्कृष्ट सुराणामपि न वर्तते। अतः इदानीं येऽपि जनाः दृश्यन्ते तेषु करुणा बुद्धि भवतु। यतोहि यथा रुग्णालयस्थ जीवः अचिरमेव तथैव विषयस्थाः जीवाः अपि अचिरमेव संसारकूपे पतिष्यन्ति। अतः अस्माभिः अपि तथैव नाम सावधानमनोभिः भाव्यम्। अपि च एतेषु विषयसुखेषु रममानानां जीवानां दर्शनद्वारैव भेदविज्ञानम् अवाप्य तेभ्यः विषयेभ्यः निवृत्तिम् अवाप्य स्वकीय आत्मनि स्थित्वा कल्याणमार्गः चेतव्यः साधनीयः इत्यनेन एव अत्र विरम्यते। ओम नमः सिद्धेभ्यः।